ओम केशवाय नमः, माधवाय नमः, नारायणाय नमः, गोविंदाय नमः, श्री कृष्ण परमात्मने नमः। हसो वृक्षाल्यः। ओम पृथ्वी मंत्रस्य मेरु विस्तरिषे सूत्रम छंदः कुर्मो देवता संशोधने विनियोग। ओम ब्रह्मदिव्यधारचक्षुषे सर्वोपचारार्थे गन्धक्षर्गाणि पुष्पाणि समर्पयामि। पृथ्वी त्वयादिता लोका देवी त्वं विष्णुनादिता त्वं च धारय मा देवी पवित्रं कुरुताशनं मां दिव्यधारचक्षुषे। ओम कृतवल्लिकाय नमः। पाजोर्हास्योरर्घ्यम् उभयाध्वनीयं सर्वङ्गेषु स्नानेयं समर्पयामि। सर्वोपचारार्थे गन्धक्षर्गाणि पुष्पाणि समर्पयामि। ज्ञानन्त्वा गणपतिगुं हवामहे प्रियानन्त्वा प्रियपतिगुं हवामहे निरेनन्त्वा निरपतिगुं हवामहे ततो ममलाभमजानिकपदमात्रमयासि गर्वदम्। नमो गणेभ्यो गणपति वशवो नमो नमो भ्रातेभ्यो भ्राजपति वशवो नमो नमो गितसेभ्यो गितस्पति वशवो नमो नमो विरूपेभ्यो विश्वरूपे वशवो नमो नमः। अम्बे अम्बिके अम्बालिके नमः। नयति गशना ससत्यस्वगः सुवधिकां गाम्भीरवासनीं। श्री गणेशाम्बिकाभ्यां नमः। ध्यानार्थे वाहनार्थे अक्षर्गाणि पुष्पाणि समर्पयामि। ओम गंगणपतये नमः। काजोर्पाद्यं हस्योरर्घ्यं मुखेयात्मनीयं सर्वङ्गेषु स्नानेयं समर्पयामि। सर्वोपचारार्थे गन्धक्षर्गाणि पुष्पाणि समर्पयामि। वस्त्रोपवस्त्रं समर्पयामि। पुष्पमालां समर्पयामि। नैवेद्यं धूपमग्रापयामि। दीपं दर्शयामि। हरिः ओम नाभ्यायासीदन्तरिक्षगं शेषादो समवदत बद्धादो मिलिषाः शोचान् ददा लोकान् कल्पयन्। हरिः ओम जलेन जनमवयन्तु देवासानि धर्माणि प्रथमान्यासन्न देहनागम् अहिमानः सजन्त यत्र पूर्वे साजः सन्ति देवाः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ सुभगाय विद्महे कमलमालाय धीमहि तन्नो गौरी प्रचोदयात्। नाना सुगन्धि पुष्पाणि तथा कालो भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणां परमेश्वर। ओम गणपतये नमः। वेदसर्वाः स्वसिनः प्रोक्ता विश्ववेदाः स्वसिनसारिक्षो अरिष्टनेमिः स्वसिनो बृहस्पति ददातु। हरिः ओम। हरिः ओम। चन्द्रमा मनसो जातचक्षोः सोजो अयायत श्रोता वायुष प्राणश मुखादग्निरयायत। हरिः ओम। श्री कृष्ण परमात्मने नमः। हरिः ओम। ब्रह्मणो अस्य मुखमासि बाहुरायण्यः पितः ओरोदरसद्वैषः पद्रागुं शूद्रो अयायत। चन्द्रमा मनसो जातचक्षोः सूर्यो अयायत श्रोता वायुष प्राणश मुखादग्निरयायत। हरिः ओम। पंडित जी साइड हो जाओ। हरिः ओम। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम कुंडलीकाक्ष मंगलाय स्नो। हरिः शांताकारं ध्वजविशयनं पद्मनाभं सुरेश्वरं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं ज्योतिर्विद्यारगम्यं वन्दे विष्णुं भवहरणं सर्वलोकैकनाथनं। नमः शम्भवाय
च मयोमवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च सदाशिवाय नमः भवानी शङ्करौ वन्दे सप्ता विश्वासरूपिणौ यागा विना न पश्यन्ति सिद्धा स्वान्ता समेश्वरं भवानी शङ्कराभ्यां नमः सवरिवाराय नमः हरिः ओम् शशिना इन्द्रो वेदशर्वाः शशिनः भोखा विश्ववेदाः शशिनः सारिक्षो अरिष्टनेमिः शशिनो बृहस्पति ददातु पयः पृथिव्यां पयो प्रदिशु पयो दिव्यान्तरिक्षे पयोदाः बृहस्पतिः प्रदिशः सन्तुमयम् विष्णोरराटमसि विष्णुः क्षत्रेशो विष्णुः शूरसि विष्णुध्रुवसि वैष्णवमसि विष्णवेत्वा अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता आदित्या देवता अमृतो देवता विश्वे देवा देवता बृहस्पति देवता इन्द्रो देवता वरुणा देवता द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति सुशान्तिर्भवतु हरि ओम् भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् ॐ शान्ति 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 हरिः ओम्